ज्ञानसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् धर्मस्य परं तप अप्राप्य मां निवर्तन्ते मृत्यु संसारपद्मनि मया ततमिदं सर्वं जगत्तव्यमूढिना मोक्षाय सर्वभूतानि न चाहं देष्वस्थितः न च मत्स्थानि भूतानि पश्यन्ति योगमैश्वरम् भूतभिन्न च भूतस्व ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पायो वृष्याम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णं मवलं प्रकृतिर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मशब्दं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरं हेतोनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो ममो भूतमहेश्वरम् मोघकर्माणो मोघज्ञानाविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यन्यन्यमनसो ज्ञात्वा भूतानिमव्ययम् युधामन्योश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रश्च महेशश्च सर्व एव महारथाः समितिञ्जयाः अश्वत्थामा विकर्णश्च सौमदत्तिर्जयद्रथः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनोद्यच्यै शङ्खं दद्मो प्रतापवान् ततः शङ्खं स्यन्दने स्थितो माधवः पर्णवश्चैव दिव्यौ शङ्खौ
दधमतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौर्णं दद्मो महाशङ्खं भीमकर्मामृकोदरः अनन्तविहारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजिताः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दध्मो पृथक् पृथक् साघोषो धातृराष्ट्राणां प्रविष्टे शस्त्रसंवादे धनुरुद्यम्य